ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य समासाश्रयविधिप्रकरणे भवामः। तस्य प्रकरणस्य तत्र 17 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः तीर्थे ये इति सूत्रस्थः कश्चन विचारः विहितः। तत्र उदाहरणानि तत्र सूत्रार्थः उदाहरणानि च दृष्टानि। सतीर्थ्यः इति उदाहरणं साधितं, यस्य च अर्थः भवति एकगुरुकः। ततः विभाषोदरे इति सूत्रं पठितं। यादौ प्रत्ययपरे विवक्षिते विकल्पेन समानशब्दस्य स इति भावः अथवा स इति आदेशः तेन क्रियते, तेन रूपद्वयं लभ्यते। सोदर्यः समानोदर्यः इति पठितं। ततश्च सूत्रं पठितं दृग्दृशवतुषु इति। तेन तत्र सदृक् सदृशः इति रूपद्वयं साधितं। ततश्च दृक्षे चेति वक्तव्यम् इति वार्तिकद्वारा तत्र दृक्ष इति शब्दे परतः अपि समान इत्यस्य सभावः भवति। तत्र च अस्माभिः क्स विधायकं वार्तिकमपि यत् पठिष्यते, परन्तु अत्र व्याख्यायां स्मृतं क्सोऽपि वाच्यः इति। अतः सदृक्षः इत्यपि विशिष्टः कश्चन प्रयोगः अस्माभिः साधितः। ततः परं सूत्रम् अस्माभिः आरब्धम् इदं किमोरीष्की इति। तस्मिन् सूत्रे तस्य सूत्रस्य च अस्माभिः सूत्रार्थः दृष्टः। पदविभागादिकं कृतं, सूत्रार्थश्च दृष्टः। सूत्रार्थः इत्थं दृष्टः। दृग्दृशवतुषु परेषु, नाम एते यदा परतः भवन्ति तदा नैव, तदा इदमः ईश् किमः की स्यात्। समानशब्दविषयस्तु पूर्वमेव समाप्तः। इदम इत्यस्य स्थाने ईश् अपि च किम् इत्यस्य स्थाने की इति भवति इति अस्माभिः तत्र दृष्टम्। इदानीम् अग्रे अस्य सूत्रस्य यानि उदाहरणानि सन्ति तेषाम् अस्माभिः सिद्धिः कर्तव्या अस्ति। एवञ्च 18 पाठः समासाश्रयविधिप्रकरणस्य आरब्धः भवति। तत्र अस्मिन् पाठे तदेव उदाहरणानि द्रष्टव्यानि इति उक्तं। व्याख्याता किं कथयति? ईश् की इति द्वे पदे इति अस्माभिः गतपाठे व्याख्यायाः अन्तिमा पङ्क्तिः पठिता। ततः ईदृक् ईदृशः इति रूपद्वयं साधनीयं वर्तते। पूर्वं दृग्दृशवतुषु इत्यस्य सदृक् सदृशः इति अस्माभिः साधितं किल, तद्वदेव ईदृक् ईदृशः इति भवति। कश्चन एव अत्र भेदः वर्तते। तत्र समानशब्दः पूर्वपदत्वेन आसीत्, अत्र तु तत्र इदं शब्दः पूर्वपदत्वेन भविष्यति एकत्र, अपरत्र तु किम् इति शब्दः पूर्वपदत्वेन भवतु। तत्र ईदृक् इति आदौ साधयामः। तत्र विग्रहः उभयत्रापि ईदृक् ईदृश इत्यत्र उभयत्रापि विग्रहः उक्तः। व्याख्यात्रा पश्यन्तु। इदमिव दृश्यते इत्यर्थे त्यदादिषु दृशेः क्विन् कयौ, नाम तदेव
त्यदादिषु दृशोनालोचने कञ्च इति सूत्रम् अस्माभिः अग्रे पठिष्यते। तेन इदम् इव दृश्यते इत्यस्मिन् अर्थे इदम् इत्यस्मात् शब्दात् दृश इति इदम् इति उपपदत्वात् दृश इति धातोः तत्र क्विन् प्रत्ययः क्रियते। केन सूत्रेण? त्यदादिषु दृशोनालोचने कञ्च इति, तेन प्रत्ययद्वयं खलु क्रियते। क्विन् इति एकः, कञ् इति चापरः। अतः तत्र इदं सु ततश्च दृश् क्विन् इत्यवस्थायाम् उपपदसमासः भवति। उपपदमतिं प्रातिपदिकसंज्ञा सुब्लुक्। क्विनः तु सर्वलोपः भवति। अतः इदं दृश् इत्यवस्थायां सूत्रं यदस्माभिः अत्र पठितं वर्तते, इदं किमोरीष्की इत्यनेन सूत्रेण इदम् इति मकारान्तस्य शब्दस्य स्थाने तत्र ईश् इति आदेशः भवति। ईश् इति षित् वर्तते, अतः अनेकाल् षित् सर्वस्य इत्यनेन सर्वादेशः सः भवति। तदेव अग्रे कथयति, पश्यन्तु व्याख्यातारं पश्यन्तु। ईशः षित्वं सर्वादेशत्वाय, नाम ईश् इत्यत्र तस्य षित्करणं, तस्य शकारः यः अनुबन्धः योजितः सः सर्वस्यापि आदेशः भवतु इति एतदर्थम् इत्युक्तम्। समीचीनम्। एवञ्च अत्र इदं स्थाने ईश् इति आगतः, तर्हि ई दृश् इत्यवस्थायां यथा अस्माभिः पूर्वं तत्र उदाहरणं साधितम्, किं सदृक् इति, तद्वत् अत्रापि अस्य उदाहरणस्य सिद्धिः भवति। तत्र तदेव आदौ व्रश्च इत्यनेन शकारस्य षकारः, मूर्धन्यषकारः, तस्य जष्ट्वेन डकारः, पुनः तस्य क्विन् प्रत्ययस्य कुः इत्यनेन गकारः, तस्य विकल्पेन चर्त्वे सति रूपद्वयं लभ्यते। ककारः अपि ककारान्तता अपि श्रूयते, गकारान्तता अपि श्रूयते। अतः ईदृक् ईदृग् इति तत्र रूपद्वयं भवति। समीचीनम्। एषा च प्रक्रिया अस्माभिः, नाम तत्र शकारस्य षकारः, तस्य जष्ट्वेन डकारः, पुनः गकारः, पुनः चर्त्वेन पक्षे ककारः, एषा प्रक्रिया अस्माभिः हलन्तपुल्लिङ्गप्रकरणे पठिता अस्ति। भवन्तः यदि स्मरेयुः अथवा क्रमेण यदि भवन्तः पठन्तः आगच्छन्तः सन्ति तर्हि अस्तु। ततः अग्रे द्वितीयं रूपं किमस्ति अत्र? ईदृशः इति। तत्रापि विग्रहः कथम्? इदम् इव दृश्यते। तत्र भेदः एकः एव। पूर्वम् ईदृक् ईदृग् इत्यत्र तु अस्माभिः क्विन् इति प्रत्ययः कृतः, अधुना कञ् इति प्रत्ययः कर्तव्यः। अतः इदं सु दृश् कञ्, कञ् वा कन् वा, वस्तु त्यदादिषु दृशोनालोचने कञ्च, कन् इति भवति वा इति, तस्य नकारस्य इति संज्ञा सन्धिवशात् कञ्च इति श्रूयते। अस्तु, तत्सूत्रम् अग्रे आगमिष्यति, पठिष्यते अस्माभिः, तस्य आहत्य अकारः एव अवशिष्यते इति। अस्तु, तर्हि तदेव उपपदसमासः, प्रातिपदिकसंज्ञा सुब्लुक्, इदम् दृशा इति नाम कञ् प्रत्ययपक्षे अथवा कन् प्रत्ययपक्षे दृशा इति अवशिष्यते इति भवति। अतः इदम् दृशा इत्यवस्थायाम् इदम् इत्यस्य स्थाने ईश् इति आदेशः। अतः ईदृशा मेलनेन ईदृशः अकारान्तः एषः शब्दः सिद्धः भवति। ईदृशः, ईदृशौ, ईदृशाः। पूर्वं तु ईदृक्, ईदृशौ, ईदृशः एवं रीत्या रूपाणि भवन्ति।
अत्र तु अकारान्तः एषः। ईदृशः ईदृशौ ईदृशाः रामशब्दवत् रूपाणि भवन्ति। इदानीम् अग्रे आगच्छन्तु। प्रयोगः साधनीयः कीदृक् इति। एवं खलु। कीदृक् इत्यत्र विग्रहः किम् इव दृश्यते इति। तत्र तत्र काशिकायां तावत् त्यदादिषु दृशोनालोचने कञ्च इत्यनेन कञ् इति ञकारान्तः च छ ज छ ञ ञ इत्यन्तः एव प्रत्ययः गृहीतः वर्तते, कन् इति नास्ति। तत्र कौमुद्यां तावत् कञ् स्यात् सत्यं। त्यदादिषु उपपदेषु अज्ञानार्थात् दृशधातोः कञ् स्यात् चात् क्विन् इति। तत्रापि ञ क ञ ञ ञकारः एव आश्रितः। अतः तत्र अस्माभिः कन् इति न कञ् इत्येव अवगन्तव्यम्। प्रत्ययः अवगन्तव्यः च वर्गान्तः। अस्तु, विशेषेण अग्रे पठिष्यते इत्युक्तमेव। भवतु, प्रकृतमनुसरामः। कीदृक् इति तत्र किम इव दृश्यते इति विग्रहः खलु। तत्र किं सुदृश् त्यदादिषु दिशोनालोचने कञ्चेत्यनेन क्विन् प्रत्ययः, तस्य सर्वलोपः, उपपदसमासः, प्रातिपदिकसंज्ञा सुबुलुक्। ततः किं दृश् इति भवति खलु। अतः किम् इत्यस्य स्थाने इदं किमोरीश् की इत्यनेन सूत्रेण की इति आदेशः उक्तः। अतः की इति भवति। अतः की दृश पूर्ववत् षत्वं जष्ट्वं कुत्वं विकल्पेन चर्त्वं रूपद्वयं लभ्यते। कीदृक् कीदृग् इति। इदानीं कीदृशः इति साधयामः। तत्रापि एकमेव नूतनं कार्यम् अस्ति। किमः स्थाने की इति आदेशः। किम् इव दृश्यते इति विग्रहः समानः। किम् इति उपपदे सति दृश् इति धातोः तत्र कञ् इति प्रत्ययः, तस्य अ इति अवशिष्यते। अतः तत्र किं दृश् इत्यवस्थायां तत्र किम् इत्यस्य स्थाने की इति आदेशः। की दृश अपि अस्ति खलु। अतः कीदृश इति सुसस्यरुत्तविसर्गे सति कीदृशः इति प्रयोगः भवति सिद्धः। समीचीनम् इति इमानि उदाहरणानि मूले उक्तानि सिद्धानि। अग्रे पश्यामः किं कथयति ग्रन्थकारः अथवा व्याख्याता। अस्तु, व्याख्याता कथयति वक्ष्यते इति। मूले किमुक्तं वतूदाहरणं तु वक्ष्यते। कुतः अत्रैव न उच्यते, अर्थात् तस्य उदाहरणस्य सिद्ध्यर्थं तत्र अन्येषामपि सूत्राणाम् अपेक्षा अस्ति। अतः अग्रे वक्ष्यते इत्यत्र अत्र तु सद्यः नोच्यते, अग्रे वक्ष्यते इति। कुत्र वक्ष्यते, क्व वक्ष्यते इति एतदर्थम् अयं कथयन् अस्ति। कः व्याख्याता पश्यन्तु। तद्धितप्रकरणे यान् इत्युदाहरणं वक्ष्यते इत्यर्थः। तत्र किमिदं भ्यां वोघः इति एकस्य विशिष्टस्य सूत्रस्य अपेक्षा भवति। तत्सूत्रावगमनात् परमेव यान् इति रूपं साधयितुं शक्यते। अपि च तत्र वतु उदाहरणे परतः तत्र
नाम इदं किमोरीष्की इत्युक्तं खलु, नाम इदम् अपि च किम् अनयोः स्थाने ईश् अपि च तत्र की इति भवति। कदा दृग्दृशु वतुषु इति परेषु तत्र अस्यापि सूत्रस्य प्रवृत्तिः वर्तते, परन्तु तत्र सूत्रान्तरमपि अपेक्षितम्। अतः तत्सूत्रं यत्र वयं पठिष्यामः किमिदं ह्यां वोघः इति यत् सूत्रं तत्र इयान् इति रूपम् अस्माभिः साधयिष्यते। यदि भवन्तः स्मरेयुः तर्हि तत्र सूत्रं यस्मात् प्रत्यये विधिस्तदादिप्रत्ययङ्गम् इति सूत्रपठनवेलायां तत्र पदकृत्यसमये नाम तदादिग्रहणं कुतः इत्यादि विचारसन्दर्भे तत्र अस्माभिः क्वचित् उदाहरणम् ईयती स्त्री इति पठ्यते अथवा स्त्री ईयती इति पठ्यते। तत्र ईयती इति साधितम् आसीत् अस्माभिः। तद्वदेव इयान् इत्यपि सिद्ध्यति पुल्लिङ्गे, परन्तु विस्तरेण तु वयम् अग्रे पठिष्यामः। वस्तुतः तत्र किमपि नास्ति, तत्र इदम् इति शब्दः भवति, तस्मात् तत्र वतुप् इति प्रत्ययः क्रियते। इदं वतुप्, तत्र इदम् इत्यस्य स्थाने वतुपः परे ईश् इति आदेशः भवति। ई वतुप्, वतुप् इत्यस्य वकारस्य स्थाने घ भवति। ई घतुप्, घकारस्य स्थाने ई आदेशः भवति। ई इय वतुप्। ततः अग्रिमा प्रक्रिया वर्तते, तत्र भत्वात् ई इत्येव लुप्यते। अतः इयान् इति रूपं तत्र साध्यते। तत्र इयान् इति रूपसाधनवेलायाम् अस्य सूत्रस्य अपेक्षा भविष्यति तद्धितेषु। कस्य सूत्रस्य? दृग्दृशवतुषु इति नैव इदं किमोरीष्की, यद्यपि दृग्दृशवतुषु इत्यस्यापि भविष्यति परोक्षत्वेन, साक्षात् तु इदं किमोरीष्की इत्यस्य भविष्यति। कुतः? यतः इदं किमोरीष्की इत्यनेन एव तत्र वतुप् प्रत्यये परतः इदमः स्थाने ईश् इति आदेशः करिष्यते। तत्र ईश् कुतः नाम तत्र वतुप् कुतः लब्धः इति कृत्वा तत्र अस्माभिः दृग्दृशवतुषु इत्यपि सूत्रं स्मर्तव्यं भविष्यति। तत्र षष्ठाध्यायस्य एषा व्यवस्था अस्माभिः तत्र अपि स्मर्तव्या भविष्यति। तद्धितेषु किमिदं विहां वोघः इति सूत्रपठनसमये इयान् इति रूपसाधनसमये। अतः तत्र अनयोः सूत्रयोः अपेक्षा अस्ति, अतः तत्रैव स्फुटीकरिष्यते। सद्यः तु कुतः न व्याख्यायते? यतः सः तद्धितविषयः तद्धितेषु वक्ष्यते, अपि च तत्र सूत्रान्तरस्यापि कस्यचित् अपेक्षा अस्ति इति कृत्वा। अतः एव कथितवान् किं व्याख्याता तद्धितप्रकरणे इयान् इत्युदाहरणं वक्ष्यते इत्यर्थः। तर्हि वयमपि तत्रैव द्रक्ष्यामः। सद्यः तद्विषये विस्तरेण चर्चा न क्रियते। अस्तु, अग्रे किं कथयति व्याख्याता? दृक्षे चेति, तत्र अग्रे कथयति इदं किमोः ईष्की वक्तव्यौ इति शेषः। मूले वार्तिकम् अस्ति खलु, पुनः दृक्षे चेति वक्तव्यम्। इमानि द्वित्राणि वार्तिकानि सन्ति, एकं पूर्वमपि पठितं दृक्षे चेति वक्तव्यम् इति, तादृशमेव वार्तिकम् अत्रापि वर्तते। अन्यानि अपि सन्ति, परन्तु अन्यानि क्वचित् अन्यत्र प्रसङ्गे पठिष्यन्ते। अत्र तावत् सदृशम् इदं वार्तिकद्वयम् अत्र प्रकरणे पठ्यते। अनुवर्तनबलात् अर्थभेदः अस्ति। अनुवर्तनबलात् अत्र अर्थः भिद्यते इति तु अस्माभिः अत्र अवगन्तव्यम्। अस्तु, ततः अत्र वार्तिकस्य अर्थः उच्यमानः वर्तते। पश्यन्तु, भवन्तः एतदपि तत्र तुलनां कर्तुम्, एतां तुलनामपि कर्तुं शक्नुवन्ति। पूर्वं यद्वार्तिकम् उक्तं दृक्षे चेति वक्तव्यम्, अत्र च यद्वार्तिकम् उच्यमानं वर्तते दृक्षे चेति वक्तव्यं, तत्र कः अर्थभेदः? व्याख्यां पश्यन्तु। इदं किमोः ईष्की वक्तव्यौ इति शेषः। नाम इदम् इत्यस्य स्थाने ईश्, किम् इत्यस्य स्थाने
की कदा यदा दृक्ष इति क्सप्रत्ययान्तः दृक्ष इति परतः भवति तदा। पूर्वं पठितस्य वार्तिकस्य कः अर्थः आसीत्? तत्र दृक्ष इति शब्दः यदा परतः भवति तदा समानस्य सभावः भवति, समानस्य सत्वं भवति, नाम समानस्य स्थाने स इति आदेशः भवति इति पूर्वं पठितम्। इति भेदः अस्ति वार्तिकद्वये अपि। एवमेव अष्टाध्याय्यां यत्र समानानि सूत्राणि अनेकस्मिन् स्थले दृश्यन्ते, समानानि एव वार्तिकानि वा अनेकस्मिन् स्थले दृश्यन्ते, तत्र प्रकरणभेदात् अथवा अनुवृत्तिभेदात् प्रसङ्गभेदात् वा अर्थभेदः अस्माभिः अवगन्तव्यः भवतु। एवं तर्हि तत्र रूपद्वयं साधनीयं। किं? तादृक् तादृशः इति नैव, तत्तु अनन्तरमस्ति। ईदृक्षः कीदृक्षः इति तत्र रूपद्वयं साधनीयं। तर्हि ईदृक्षः ईदृक्षः इत्यत्र कथं विग्रहः कर्तव्यः इति चेत् इदम् इव दृश्यते इत्येव विग्रहः। कस्य? ईदृक्षः इत्यस्य। इदं सु इति उपपदत्वात् दृश् इति धातोः तत्र क्स प्रत्ययः, क्सोऽपि वाच्यः इति वार्तिकं यत् पूर्वं पठितम्, एवं खलु? तर्हि तत्र इदं सु दृश् क्स वा न वा? दृश् इति षकारस्य षत्वं, ततः यथा अस्माभिः अत्र प्रक्रिया पठिता खलु, सदृक्षः इत्यत्र तद्वत् अत्रापि प्रक्रिया। ष इत्यस्य स्थाने, नाम ईदृश इत्यस्य स्थाने षकारस्य स्थाने ष केन? व्रश्च इत्यनेन। अतः ईदृश क्स, एवं खलु? क्स इत्यस्य स अवशिष्यते। कित्करणं तु तत्र दृश् इत्यस्य गुणः न भवतु एतदर्थं पुगन्तलघुपदस्य च इत्यनेन, अन्यथा दर्श इति भविष्यति। गुणः केन निषिध्यते? एतेन। कः एषः? ङिति च इति सूत्रं यद् वर्तते तेन। अस्तु, षडहोः कः सि इत्यनेन तर्हि षकारस्य स्थाने ककारः। अतः तत्र इदं दृश्, इदं दृक् स षत्वम् आदेशप्रत्ययोः इत्यनेन। इदं दृक् ष कषयोः योगे क्ष, इदं दृक्ष। एतस्याम् अवस्थायां तत्र दृक्षे चेति वक्तव्यम् इत्यनेन वार्तिकेन इदम् इत्यस्य स्थाने ईश् इति आदेशः। अतः स च आदेशः शित्वात् सर्वस्यापि भवति। अतः ईदृक्ष इति सिद्ध्यति। सु सस्य ऋत्वे विसर्गे सति ईदृक्षः इति प्रयोगः सिद्धः भवति। समीचीनम्। एवमेव कीदृक्षः, अन्या प्रक्रिया समग्रा अपि समाना अस्ति। किमः स्थाने की इति आदेशः, किम् इव दृश्यते इति विग्रहः। समीचीनं। ततः तदेव यथा पूर्वम् अस्माभिः दृक्ष इति शब्दः साधितः, दृशशब्दात् दृश् इति धातोः क्सप्रत्ययः, स च कृतुप्रत्ययः, अतः दृक्ष इति शब्दः सिद्धः भवति। तत्र षत्वं कत्वं नाम तदेव षडोः कः सि इत्यनेन, तदनन्तरं षत्वम् इत्यादि विधाय दृक्ष इति सिद्धे कीदृक्ष नाम किं दृक्ष इत्यवस्थायां किम् इत्यस्य स्थाने दृक्षे चेति वक्तव्यम् इत्यनेन वार्तिकेन की इति आदेशः। अतः कीदृक्ष इति प्रयोगः सिद्ध्यति। आहत्य तत्र सस्य ऋत्वे विसर्गे सति कीदृक्षः इति लभ्यते। समीचीनम्। ततः
अत्र एतद्वार्तिकस्य एतावान् विचारः समाप्तः। इदानीम् अग्रे कथयति व्याख्याता। किं कथयति पश्यन्तु। आसर्वनाम्नः इति सूत्रं पूर्वं पठितं वर्तते। तत्र शब्दाधिकारप्रकरणे आसर्वनाम्नः इति सूत्रं पठितम् अस्ति। तेन सूत्रेण किं क्रियते तद् अस्माभिः अत्र भवति स्मर्तव्यम्। एवं खलु। वस्तुतस्तु अष्टाध्याय्याम् इदं सूत्रमत्रैव अस्ति। नाम पूर्वं सूत्रं किं पठितम् अस्माभिः पश्यन्तु। इदं किमोरीष्की 89तमं सूत्रम् आसीत् खलु, अथवा 91तमं सूत्रं। ततः परमेव साक्षात् सूत्रं वर्तते आसर्वनाम्नः। किमुच्यते? सर्वनाम्नः आकारादेशः भवति दृग्दृशवतुषु परतः इति। तत्र हलन्ताधिकारे शकारान्तानां शब्दानां कथनसमये, पुल्लिङ्गाधिकारे शकारान्तानां शब्दानां व्यवस्थायाः कथनसमये इदं सूत्रं तत्र अपेक्षानुसारं तत्रैव व्याख्यातं। वस्तुतः तस्य क्रमः तु अधुना वर्तते। अतः अत्र आगत्य तत्सम्बन्धिनीं व्यवस्थां पुनः स्मारयन् अस्ति। पश्यन्तु। आसर्वनाम्नः पूर्वं पठितं सूत्रं स्मारयति। तत्र विशिष्य कार्याणि अत्र आगत्य वक्तव्यानि सन्ति। अतः तस्य स्मरणम् अत्र क्रियते इति। किं कथयति व्याख्याता? आ इति लुप्तप्रथमाकं तत् सूत्रं शब्दाधिकारे व्याख्यातं भवति। तत्रापि इदं सर्वम् उक्तं। समीचीनं। तत्र ततः एकं वार्तिकमपि अत्र पठितं किल। पश्यन्तु। दृक्षे च इति। वस्तुतः एतद् वार्तिकम् अन्यत्रापि काशिकादिषु वा अन्यत्रापि इत्थं तत्र श्रूयते। कथं? दृक्षे चेति वक्तव्यम् इत्येव। तर्हि दृक्षे चेति वक्तव्यम् इत्येव इदमपि वार्तिकम्। अतः दृक्षे चेति वक्तव्यम् इदानीं तृतीयं वार्तिकम् अस्माभिः पठ्यमानं वर्तते इति चिन्तयन्तु। एवं खलु। नाम दृक्षे चेति वक्तव्यं नाम तत्र आसर्वनाम्नः इत्यत्र दृक्षे चेति इति वार्तिकं यत् पठितं तेन किमुच्यते? नाम दृक्षशब्दे परतः अपि तत्र किं भवति? सर्वनाम्नः आ इति आदेशः भवति। अतः अत्र आहत्य नाम युगपत् सर्वाणि रूपाणि कथयन्नस्ति मूले। किं? तादृक्, तादृशः, तावान्, तादृक्षः इति इमानि रूपाणि साधनीयानि वर्तन्ते। तर्हि तादृक्, तादृशः इति व्याख्याता कथयति। तदिव दृश्यते इत्यर्थे त्यदादिषु दृशोनालोचने किञ्च इति क्विन् कयौ। समीचीनं। तर्हि तदिव दृश्यते इत्यवस्थायां तद् इति उपपदत्वात् दृशधातोः क्विन् प्रत्ययः सर्वलोपः। एवं वा न वा? अतः तद् दृश् इति अवशिष्यते क्विनः पक्षे। ततः कथयति अग्रे। तदोदकारस्य आत्वे सवर्णदीर्घः। तद् इत्यत्र यः दकारः तस्य आसर्वनाम्नः इत्यनेन सूत्रेण आकारादेशः भवति। अतः ता दृश् इति भवति। तादृश इत्यवस्थायां पूर्ववत् षत्वं डत्वं कुत्वं चर्त्वम् इत्यादि सर्वं विधीयते। तादृक्, तादृग् इति रूपद्वयं सिद्ध्यति। समीचीनं। द्वितीयं रूपं पश्यन्तु। तादृशः त्यदादिषु दृशोनालोचने कैञ्च इत्यनेन कैं प्रत्ययपक्षे तद् दृश् कैं। तत्र तदेव कञः अवशिष्यते। तद् दृश् तद् दृशा। ततः
आसर्वनाम्नः इत्यनेन सूत्रेण तकारस्य स्थाने आदौ तु तत्र आसर्वनाम्नः इत्यनेन न खलु दृक्षे चेति वक्तव्यम् इत्यनेन। गत उदाहरणे अपि दृक्षे चेति वक्तव्यम् इत्यनेन एव। तर्हि आसर्वनाम्नः इति किमर्थं पठितम्? आसर्वनाम्नः इति नाम इति सूत्रे इदम् इदं वार्तिकं पठितम् इति नैव। दृश्यशब्दे परतः तु आसर्वनाम्नः इत्यनेनैव। सत्यं सत्यं सत्यं, तत्र तु आसर्वनाम्नः इत्यनेनैव। वार्तिकस्य अपेक्षा दृक्षशब्दे परतः। अस्तु अस्तु। तर्हि आसर्वनाम्नः इत्यनेन दकारस्य स्थाने आकारः सवर्णदीर्घः तादृश इति, तादृश इति आयाति। सुप्रत्ययः सस्य रुत्वे विसर्गे सति तादृशः इति पुल्लिङ्गे सिद्ध्यति। अन्यान्यलिङ्गेषु अपि तत्र रूपाणि ज्ञातव्यानि। अस्तु, तदनन्तरं किं रूपम् अस्ति? तावान् इति रूपं वर्तते। वतु प्रत्ययपरतः एषा व्यवस्था। तत्र कथयति व्याख्याता, पश्यन्तु। तत्परिमाणम् अस्येति विग्रहे यत्तदेतेभ्यः परिमाणे वतुपु इत्यनेन सूत्रेण वतुपु इति प्रत्ययः भवति। एवं खलु? अतः का स्थितिः जायते? तद् वतुप्। वतुपः किम् अवशिष्यते? वत्। तद् वत् इति अवशिष्यते। इदानीं तद्वत् इत्यवस्थायाम् आसर्वनाम्नः इत्यनेन तद् इत्यस्य तद् इत्यस्य शब्दस्य दकारस्य स्थाने आकारादेशः। त आवत्, तत्र तावत् इति मूलशब्दः सिद्धः भवति। समीचीनं। तावत् इत्यवस्था तावत् इत्यतः सुप्रत्ययः। नुमागमः तावनत सु, एवं खलु? तत्र उपधा दीर्घः तावानतसु। सोर्लोपः संयोगान्तस्य लोपः इत्यनेन तकारस्यापि लोपः तावान् इति रूपं सिद्ध्यति। अस्यापि सिद्धिः अस्माभिः पूर्वं कृता अस्ति। अतः स्वादिकार्याणि अत्र भवतां सुपरिचितान्येव। तावान् इति प्रयोगः सिद्ध्यति। स्त्रीलिङ्गे तु तावती, नपुंसकलिङ्गे तावत् इत्येव। एवं किल? ततः अग्रे किं कथयति? तादृक्ष इति। तत्र वार्तिकस्य सम्बन्धः अस्ति। यत् अत्र वार्तिकं पठितं किं? दृक्षे च। वस्तुतः अन्यत्र तद्वार्तिकम् एवमेव दृश्यते, दृक्षे चेति वक्तव्यं, परन्तु अत्र लाघवेन उक्तं दीक्षितेन। दीक्षे च नाम दृक्षशब्दे परतः अपि तद् इति शब्दस्य दकारस्य आ इति आदेशः भवति इत्यर्थः। अतः ता दृक्षशब्दस्य तु सिद्धिः भवद्भिः ज्ञाता एव। एवं किल? क्सोऽपि वाच्यः इति क्सप्रत्ययान्ततया यथा पूर्वं दृक्ष इति शब्दः साधितः तद्वद् अत्रापि। अतः तद् दृक्ष इत्यवस्थायां तदेव दृक्षे चेति वक्तव्यम् इत्यनेन वार्तिकेन दकारस्य स्थाने आकारः सवर्णदीर्घः तादृक्ष। सुसस्य रुत्वे विसर्गे सति तादृक्षः इति रूपं सिद्ध्यति। तदिव दृश्यते इति विग्रहः इति व्याख्यात्रा उक्तम्। अस्तु, अग्रे किं कथयति? व्याख्यातारं पश्यन्तु। अमूदृगित्यत्र प्रक्रियां दर्शयति। इदानीम् अग्रे रूपाणि साधनीयानि। अमूदृशः, अमूदृक्, अमूदृक्षः इति इमानि रूपाणि साधनीयानि। समीचीनं। दीर्घ इति उपरि उच्यते। दीर्घ इति नाम अदस आत्वे कृते सवर्णदीर्घः इति। कथं विग्रहः? अमूदृक्षः इत्यत्र अमूदृक्, अमूदृशः, अमूदृक् इत्यत्र अथवा अमूदृक्षः इत्यत्र वा विग्रहः कथम्? अधः इव दृश्यते अथवा वस्तुतः
असौ इव दृश्यते इति पुल्लिङ्गे विग्रहः कर्तव्यः। पुल्लिङ्गे कथं विग्रहः? असौ इव दृश्यते इति। यतः अदसशब्दः वर्तते तत्र। स्त्रीलिङ्गे अपि सम्भवति, नपुंसकलिङ्गे अपि सम्भवति, परन्तु निष्पन्नं यदुदाहरणं तद्भिन्नं भिन्नं भवति, विग्रहाः अपि भिन्नाः भवन्ति। स्त्रीलिङ्गे पुल्लिङ्गे असौ इव दृश्यते इति विग्रहः स्थापनीयः, पुल्लिङ्गे अपि असौ इव दृश्यते इति विग्रहः स्थापनीयः, नपुंसकलिङ्गे तु अदः इव दृश्यते इति विग्रहः स्थापनीयः। समीचीनम्। आम्, तर्हि तत्र असौ इव दृश्यते इति विग्रहे अदस् इति उपपदत्वात् दृशधातोः क्विन् क्विन् एषः आदौ कञन्तं साधयन् अस्ति। अस्तु, कञ्यं कुर्मः। दिशो नालोचने त्यदादिषु दिशो नालोचने कञ्च इत्यनेन कञ्, तस्य अ इति अवशिष्यते, अतः दृश इति सिद्ध्यति। अतः अदस् दृश इत्यवस्थायां तत्र मूले यदुक्तं दीर्घः, तत्र व्याख्याता कथयति अदसात्वे कृते सवर्णदीर्घः इति। तर्हि दीर्घे सति किमायातम्? अदा नाम स इत्यस्य खलु आत्वं क्रियते। अद आ दृश सवर्णदीर्घः अदादृश। अदादृश इत्यवस्थायां नाम सवर्णदीर्घादिगं विधाय मूले उक्तं मत्वोत्वे, ततः मत्वो ऊत्वम् ऊत्वमत्वे इत्यर्थः इति। केन सूत्रेण? अस्माभिः शब्दाधिकारे सूत्रं विस्तरेण पठितं। तत्र अदसोसेर्दादुदोमः तेन सूत्रेण इत्यर्थः। समीचीनम्। अतः तत्र विशेषेण अवधानं कर्तव्यम्। तेन अदा अदा इत्यत्र नाम दकारस्य मकारादेशः अपि तेनैव, केन अदसोसेर्दादुदोमः। अतः किं जातम्? अमा दृश। पुनः तेनैव सूत्रेण आ इत्यस्य स्थाने मात्रासाम्यात् ऊत्वमपि, आ इति दीर्घः, अतः तस्य स्थाने दीर्घः एव ऊ इति वर्णः। अतः अमू अम् उ अमू दृश अमूदृश सस्य ऋत्वे विसर्गे सति अमूदृशः इति प्रयोगः सिद्ध्यति। समीचीनं। ततः अमूदृक् इति उक्तं खलु। क्विन् प्रत्ययस्य पक्षे अमूदृक् इति रूपं भवति। दृक् इति शब्दस्य सिद्धिः अस्माभिः ज्ञायते क्विन् प्रत्ययान्ततया। अतः तत्रापि अदसशब्दस्य तत्र आत्वं केन? त्यदादिनामः। अपि च तदेव सवर्णदीर्घः अदा अदादृक् अदादृश् इति लभ्यते। अदादृश् इत्यवस्थायां तदेव अदसोसेर्दादुदोमः इत्यनेन दकारस्य स्थाने मकारः, आकारस्य स्थाने च ऊकारः, अर्थात् उत्तमत्वम् इत्यर्थः। मूले तु मत्वोत्वे इत्युक्तं, व्याख्याता तु उत्तमत्वे इति कथयन् अस्ति। अस्तु, परन्तु कार्यद्वयं तु उभयमपि कार्यम् इष्टं। तत्र कस्यचित् कार्यस्य पूर्वं प्रवृत्तिः स्यात्, तेन अन्यस्य कार्यस्य बाधः स्यात् इति तु नास्ति अत्र। अतः उत्वं वा पूर्वं कुर्वन्तु, मत्वं वा पूर्वं कुर्वन्तु, केन? अदसोसेर्दादुदोमः इत्यनेन। अतः नास्ति अत्र विशेषः इत्येव सद्यः मूलं व्याख्यातारञ्च दृष्ट्वा भाति। विशेषेण तु अस्माभिः इदं सूत्रं स्पष्टतया तत्र सूक्ष्मतया शब्दाधिकारे हलन्तपुल्लिङ्गप्रकरणे व्याख्यातं, तत्र गत्वा द्रष्टव्यम्। अस्तु, एवं तर्हि अमूदृश् इति अमूदृश् सु इत्यवस्थायां तदेव पूर्ववत् षत्वं जष्ट्वं कुत्वं विकल्पचर्त्वम् अमूदृक् अमूदृग् इति रूपद्वयं लभ्यते। एवं वा न वा? आम्। ततः परं तत्र तृतीयमपि रूपं साधितं खलु, अमूदृक्षः इति। तदेव अत्र दृक्षे चेति वक्तव्यं, दृक्षे च इति यत् तृतीयं वार्तिकं पठितं, दृक्षे चेति वक्तव्यम् इत्यस्य एव
तत्र लघुरूपं तेन दृक्षशब्दे परतः अपि तत्र अदस् इति शब्दस्य आत्वं अतः तत्र तद् नैव अदस् दृक्ष इति च कथं सिद्ध्यति वयं जानीमः। अदस् दृक्ष इत्यवस्थायां तदेव दृक्षे चेति वक्तव्यम् इत्यनेन आत्वं पूर्वदेव सवर्णदीर्घः पूर्ववत् एव सवर्णदीर्घः उत्वमत्वे च नाम त्यदादिश क्षन्तव्यः किम् अदसोसेर्दादुदोमः इत्यनेन उत्वमत्वे च भवतः इत्यर्थः। अतः प्रयोगः तत्र सिद्ध्यति एषः। कः अमूदृक्षः अतः विशिष्टाः एते प्रयोगाः। अर्थसाम्यं परन्तु रूपभेदः। अग्रे व्याख्याता किं कथयति तत् पश्यामः। अहसेः इति व्याख्याने अपि अकारेण आकारस्य ग्रहणात् उत्वमत्वे इति तत्र कश्चन विशिष्टः विचारः अस्माभिः पठितः आसीत्, भवन्तः स्मरेयुः। हलन्तपुल्लिङ्गप्रकरणे अदसोसेर्दादुदोमः इत्यत्र एव अदध्रिङ् इत्यादि प्रयोगसाधनसमये तत्र उच्यते अहसेः अहसेः सकारस्य स्थाने यस्य सः असिः तस्य असेः इति व्याख्यानात् त्यदाद्यत्वविषये एव मुक्तं नान्यत्र इत्यादि पक्षः तत्र कश्चन साधितः। अदसोसेद्रेः पृथङ्मुत्वं केचिदिच्छन्ति लत्ववत् केचिद् अन्त्य सदेशस्य नेत्येके असेर्हि दृश्यते इति काचित् कारिकापि तत्र पठिता आसीत्। अतः तत्र नाम अभिप्रायः एषः, तत्र अदसोसेर्दादुदोमः इत्यत्र अदसोसेः इत्यत्र अहसेः इत्येवमपि तत्र व्याख्यानं क्रियते। अतः तादृशव्याख्यानकरणे अपि अकारेण आकारस्यापि ग्रहणात् अत्र उत्वमत्वं भवितुम् अर्हति इति तत्र क्लेशो नास्ति इति एषा पङ्क्तिः तस्यैव अत्र स्पष्टा भवितुमर्हति। येन अदसोसेर्दादुदोमः इति हलन्तपुल्लिङ्गप्रकरणे शब्दाधिकारे इत्यर्थः, अदसोसेर्दादुदोमः इति सूत्रस्थः विचारः सूक्ष्मतया पठितः वर्तते भवतु। अतः भवतां यैः तत्र स्पष्टता वर्तते तेषाम् एषा पङ्क्तिः अपि स्पष्टा एव अस्ति। यदि स्पष्टता नास्ति तर्हि तत्र गत्वा पुनः एकवारं द्रष्टुं शक्यते। सद्यः अत्र यदि तद्विषये कथयामि तर्हि अदसोसेर्दादुदोमः इति सूत्रं पुनः व्याख्यातव्यं भवेत्। अत्र विषयः गौरवाय स्यात् अनपेक्षितत्वात्। सम्बन्धः मया ज्ञापितः, भवन्तः अधिकस्पष्टतायै तत्र गत्वा द्रष्टुं शक्नुवन्ति। भवतु नाम। एवञ्च इति कश्चन विचारः अथवा किञ्चन क्षेत्रं दृग्दृशु वतुषु अथवा इदङ्किमोरु रीष्कि इत्यस्य किञ्चन क्षेत्रम् अस्माभिः एतावता स्पृष्टम्। इदानीम् अग्रे कानिचन सूत्राणि षत्वप्रकरणस्य अत्र उच्यमानानि सन्ति। नाम तत्र षत्वप्रकरणे अपि केचन षत्वविधयः, यद्यपि षत्वविधिः तु एक एव, परन्तु तत्तन्निमित्तभेदात् तस्य प्रवृत्तिः भिद्यते तावदेव। एवञ्च तत्र क्वचित् षत्वविधानं समासम् आश्रित्य प्रवर्तते इति कृत्वा समासाश्रयविधिप्रकरणे अस्मिन् तत्र षत्वव्यवस्था काचित् स्मर्यमाणा वर्तते।
तत्र सूत्रम् इदानीम् अष्टमम् अध्यायं प्रति नयन्नस्ति अस्मान् ग्रन्थकर्ता। तत्रापि तृतीयः पादः भवति, त्रिपादी भवति। तत्र अशीतितमं सूत्रम् इदं भवति। समासेऽङ्गुले सूत्रं भवति। एकक्षणम्, अष्टाध्यायीं किञ्चित् पश्यन्नस्मि। 8380 अस्तु, सूत्रमस्ति, पश्यन्तु कौमुद्यां। समासेऽङ्गुले सङ्गः इति अष्टमाध्यायस्य तृतीयपादस्य अशीतितमं सूत्रम्। पदच्छेदः सूत्रस्य आदौ द्रष्टव्यः। समासे इति सप्तमी विभक्तेः एकवचनं भवति। अङ्गुलेः इति पंचमी विभक्तेः एकवचनं भवति। सङ्गः इति प्रथमा विभक्तेः एकवचनं भवति। समीचीनं। तत्र सूत्रमिदं व्याख्यात्रा न व्याख्यातं। समासेऽङ्गुले सङ्गः तावदेव सूत्रम् उक्त्वा अग्रिमं सूत्रं कथयति। व्याख्यातम् इति भाति। सूत्रत्रयमपि अग्रे यत् षट्विधायकं सूत्रत्रयम् उच्यमानं वर्तते। किं समासेऽङ्गुले सङ्गः भीरोः स्थानम्, अपि च तत्र ज्योतिरायुषस्तोमः इति एतत् सूत्रविषये युगपदेव किमपि वदन्नस्ति। तद् वयम् अग्रे द्रक्ष्यामः। सद्यः वयम् इमानि सूत्राणि तत्र यथा पूर्वं वयं सर्वं सूत्रं पठन्तः स्मः, तद्वत् सर्वाणि इमानि सूत्राणि पठित्वा तदनन्तरं व्याख्यायाः आरम्भं कुर्मः। व्याख्यां ततः परं स्प्रक्ष्यामः। भवतु नाम। तत्र समासेऽङ्गुले सङ्गः इत्यत्र पदच्छेदः दृष्टः। समस्तपदम् अत्र न किमपि वर्तते। तत्र अनुवर्तनविचारः द्रष्टव्यः, किं किम् अनुवर्तते इति। तत्र सङ्गः इत्यत्र कश्चन विचारः उच्यते। षष्ठ्याः स्थाने प्रथमा अत्र व्यत्ययेन इति प्रथमवृत्तिकारः कथयति। षष्ठ्याः स्थाने प्रथमा अस्ति। क्व अस्ति प्रथमा? सङ्गः इत्यत्र व्यत्ययेन भवति। वस्तुतः सङ्गस्य इति अस्ति, इति अर्थः बोध्यः, परन्तु प्रथमा तत्र षष्ठ्याः स्थाने वर्तते व्यत्ययेन। स च व्यत्ययः अस्माभिः पूर्वं चर्चितः असकृत्। अस्तु, अत्र कानि कानि पदानि अनुवर्तन्ते तत् अस्ति अस्माभिः द्रष्टव्यम्। इतः पूर्वं 55 सूत्रं वर्तते। तस्मिन्नेव अध्याये तत्र भवन्तः पश्यन्ति यदि, तस्मिन्नेव च पादे सहे साडस्सः इति एतस्मात् सूत्रात् सः इति अनुवर्तते। ततः तत्र 58 सूत्रं वर्तते। नुं विसर्जनीयशर्व्यवायेऽपि। ततः नुं विसर्जनीयशर्व्यवायेऽपि इत्यस्य अत्र अनुवर्तनं भवति। ततः 55 सूत्रं भवति अपदान्तस्य मूर्धन्यः। तत्समग्रमपि सूत्रमत्र अनुवर्तते, अपदान्तस्य मूर्धन्यः इति। ततः एकं सूत्रं वर्तते द्वितीयपादे, अष्टोत्तरशततमं सूत्रं भवति तयोर्द्विवावचसंहितायां। ततः संहितायाम् इत्यस्यापि अनुवर्तनं वर्तते। समीचीनं। ततः सूत्रार्थः द्रष्टव्यः। मूले सूत्रार्थः उक्तः अस्ति। किमुक्तम्? अङ्गुलिशब्दात् सङ्गस्य सस्य मूर्धन्यः स्यात् समासे। इदानीं सूत्रार्थं दृष्ट्वा भवन्तः चिन्तयन्तः स्युः, तत्र किमर्थं व्यत्ययेन षष्ठ्यर्थे प्रथमा इति उच्यते।
सूत्रार्थं पश्यन्तु। अङ्गुलिशब्दात् सङ्गस्य सस्य अर्थात् अङ्गुलिशब्दः यः वर्तते तस्मात् परः सङ्गशब्दः यः भवति तस्य सङ्ग इति शब्दस्य यः सकारः तस्य सकारस्य षत्वं भवति इत्यर्थः। समीचीनम्। अतः तत्र अङ्गुलिसङ्ग तत्र विग्रहः कथं स्थापनीयः अङ्गुलेः सङ्गः इति। सङ्गः नाम तेन सह एव समीपे एव सविधे एव यः सन्निधिः वर्तते तादृशः सन्निधिः सङ्गशब्देन वक्तुं शक्यते। नाम अङ्गुल्याः सविधे एव अङ्गुल्या सह स्पर्शं प्राप्नुवन् एव इव। अतः अङ्गुलेः सङ्गः इति विग्रहे अङ्गुली ङस् सङ्गसु इति अलौकिकविग्रहे च षष्ठी तत्पुरुषसमासः षष्ठी इत्यनेन प्रातिपदिकसंज्ञा सुब्लुक् अङ्गुलिसङ्ग इति लभ्यते। अङ्गुलिसङ्ग इत्यवस्थायां वयं पश्यन्तः स्मः अङ्गुलिशब्दात् परतः सङ्ग इति शब्दः अस्ति। अतः सङ्ग इत्यस्य सकारस्य स्थाने मूर्धन्यादेशः भवति। षकारादेशः ष इति मूर्धन्यः भवति। केन समासे अङ्गुले सङ्गः। अतः अङ्गुलिसङ्गः इति तत्र रूपं सिद्ध्यति। अङ्गुलिसङ्गायवागूः इति वृत्तौ उदाह्रियते। अङ्गुलिसङ्गो गाः सादयति इति अन्यत् किमपि उदाहरणं तत्र दत्तं वर्तते। एवं रीत्या अङ्गुलिसङ्गः इति सिद्ध्यति। अग्रे कथयति समासे किम् अङ्गुले सङ्गः नाम समासे एव एषा व्यवस्था मूले उक्तं खलु। नाम समासे गम्यमाने एव एषा व्यवस्था ज्ञातव्या षत्वव्यवस्था। समासः नास्ति विग्रहवाक्यम् अस्ति तर्हि तु अङ्गुलेः सङ्गः इत्येव वक्तव्यं तत्र षत्वं न भवति इत्यर्थः। समीचीनम् इति तत्र प्रथमं सूत्रं पठितम् अत्र षत्वविधायकं नाम समासाश्रय विधिप्रकरणे प्रथमं। यद्यपि तत्र तु अन्यानि अपि षत्वविधायकानि सूत्राणि इतः पूर्वं वर्तन्ते क्व अष्टमाध्यायस्य तृतीयपादे। अस्तु ततः अग्रिममेव सूत्रं भवति साक्षात् अष्टाध्याय्यामपि किन्तद् भीरोः स्थानम् इति। तत्र भीरु इति उकारान्तस्य शब्दस्य पञ्चमी विभक्तेः एकवचने भीरोः इति पदं भवति। ततः स्थानम् इति द्वितीयं पदं वर्तते। तत् प्रथमान्तं वर्तते। प्रथमायां तत् श्रूयते परन्तु षष्ठ्यर्थे तत्र प्रथमा वर्तते। कथं यथा पूर्वम् अस्माभिः व्यत्ययेन षष्ठ्यर्थे प्रथमा उक्ता तद्वद् अत्रापि षष्ठ्यर्थे प्रथमा इत्यर्थः। समीचीनं। समासे अङ्गुले सङ्गः इत्यस्मात् समासे इत्यनुवर्तते। सहे साडस्सः इत्यस्मात् सः इत्यनुवर्तते। नुं विसर्जनीय शर्व्यवायेपि इति अनुवर्तते। अपदान्तस्य मूर्धन्यः इति अधिकारः अत्र वर्तते। संहितायाम् इत्यस्यापि अनुवर्तनं यथा पूर्वं वर्तते। अतः सूत्रार्थः कथं वक्तव्यः तदर्थं मूले पश्यन्तु। मूले सूत्रार्थः उक्तः। किमुक्तं भीरुशब्दात् स्थानस्य नाम स्थान इति यत् शब्दं स्थान इति यः शब्दः वर्तते तस्य यः सकारः तस्य सकारस्य मूर्धन्यः इति आदेशः भवति। कदा समासे मूर्धन्यः स्यात् समासे इति। तर्हि कथं विग्रहः भीरोः स्थानम् इति लौकिकविग्रहः। भीरु न स्थान सु इति अलौकिकविग्रहः। षष्ठी इति समासः प्रातिपदिकसंज्ञा सुब्लुक् भीरु इत्यस्य पूर्वनिपातः भीरु स्थान। भीरु स्थान इत्यवस्थायां भीरोः स्थानम् इत्यनेन सूत्रेण भीरुशब्दात् परतः स्थानशब्दस्य सकारस्य मूर्धन्यादेशः
तदा ष इति तत्र आयाति, आहत्य रूपं लभ्यते भीरुष्ठानम् इति। अतः तदेव भीरुष्ठान इति आदौ शब्दः लभ्यते, ततः सुप्रत्ययः, तस्य स्थाने अम् इति आदेशः पूर्वरूपादिकं विधाय भीरुष्ठानम् इति रूपं सिद्धं भवति। समीचीनं। कथयति असमासे तु भीरोः स्थानं प्रत्युदाहरणं प्रस्तौति। नाम समासे सत्येव, यतः कुतः, यतः समासे इत्यनुवर्तते इत्यर्थः। समासे सत्येव, यत्र तु वाक्यत्वेन उच्यते तत्र इदं षत्वं न, तत्र तु भीरोः स्थानम् इत्येव वक्तव्यम् इत्यर्थः। एवं किल इति षत्वस्य द्वितीयं सूत्रम्। अग्रिमं पश्यामः। अग्रिमं सूत्रं वर्तते अत्र अष्टाध्याय्यां तु तावत् अग्नेः स्तुतस्तोमसोमाः इति सूत्रं भवति। तत्सूत्रम् अत्र न व्याख्यातं, प्रकरणान्तरे व्याख्यातं स्यात्। अग्निष्टुत्, अग्निष्टोमः, अग्निशोमौ इत्यादीनि तस्य उदाहरणानि भवन्ति। प्रायः वैदिकप्रकरणे व्याख्यातं स्यात् अथवा अन्यत्र व्याख्यातं स्यात्। अग्रिमं सूत्रं, ततः अपि अग्रिमं सूत्रं व्याख्यायते। अष्टाध्याय्याम् अग्रिमं सूत्रं भवति ज्योतिरायुषस्तोमः इति अस्ति सूत्रम् अग्रिमं। तत्र पदच्छेदः द्रष्टव्यः। ज्योतिरायुषः पञ्चमी विभक्तेः एकवचनान्तं भवति। कस्य शब्दस्य? ज्योतिरायुष इति शब्दस्य। स्तोमः इति तु प्रथमान्तं भवति। तत्र ज्योतिश्च आयुश्च, ज्योतिरायुषी नैव, ज्योतिश्च आयुश्च ज्योतिरायुष् अथवा ज्योतिरायुः इत्येव उच्यते। कुतः? यतः समाहारद्वन्द्वः अत्र आश्रितः, इतरेतरयोगः नाश्रितः। अतः समाहारद्वन्द्वस्थात् ज्योतिरायुष् इति शब्दात् पञ्चम्यां विभक्तौ ज्योतिरायुषः इति अत्र प्रथमं पदं श्रूयते। पञ्चम्यन्तं समाहारद्वन्द्वः तत्र अस्ति इति भवन्तः बुद्धौ स्थापयन्तु। स्तोमः इत्यत्र तु प्रथमाविभक्तेः एकवचनम् अस्ति एव। तत्र स्तोमशब्दस्य अर्थः ज्ञातव्यः। समूहः इत्यस्मिन् अर्थे उपयुज्यते स्तोमशब्दः। अस्तु, तर्हि अग्रे गच्छामः। अग्रिमं सोपानं भवति अनुवृत्तिविचारस्य। समासेऽङ्गुले सङ्गः, ततः समासे इत्यनुवर्तते। सहे साडस्सः इत्यतः सः इत्यनुवर्तते। नुं विसर्जनीये शर्व्यवायेऽपि इत्यनुवर्तते। अपदान्तस्य मूर्धन्यः इत्यस्य अधिकारः अस्ति संहितायाम् इत्यस्यापि अधिकारः अनुवर्तनं वा वर्तते एव। इदानीं सूत्रार्थं पश्यामः। मूले सूत्रार्थः उक्तः। आभ्यां स्तोमस्य, आभ्यां काभ्यां? ज्योतिष् इति शब्दात् अथवा ज्योतिस् इति सकारान्तात् शब्दात्, अपि च स्तोम इति शब्दात् परतः नैव ज्योतिस् इति शब्दात् आयुस् इति शब्दात् अथवा ज्योतिष इति शब्दात् आयुष इति शब्दात् वा तत्र मूलावस्थायां सकारान्तता एव भवति। पश्चात् षत्वं विधाय षकारः लभ्यते। अतः तत्र स्पष्टतायै कथञ्चिदपि वक्तुं शक्यते। विशेषस्तु उदाहरणे ज्ञास्यते। तर्हि ज्योतिष इति शब्दात् आयुष इति शब्दाच्च तत्र परतः
स्तोम इति शब्दः यदि भवति तर्हि तस्य स्तोम इति शब्दस्य यः सकारः तस्य सकारस्य मूर्धन्यादेशः भवति इत्युच्यते। अतः तत्र सूत्रार्थस्य अयमभिप्रायः। आभ्यां नाम ज्योतिस् आयुस् इति आभ्यां शब्दाभ्यां स्तोमशब्दस्य स्तोमस्य सस्य मूर्धन्यः स्यात् समासे इति। उदाहरणं दीयते ज्योतिष्टोमः इति। कथं तत्र विग्रहः कर्तव्यः इति चेत् ज्योतिषः स्तोमः, स्तोमः नाम समूहार्थे प्रयुक्तः खलु, अथवा कस्य तत्र ऋत्विग्भिः सम्पाद्यमानः कश्चन यागविशेषोऽपि भवति, तस्य अपि नाम भवति ज्योतिष्टोमः। तत्र ज्योतिषां ष्टोमः कदाचित् स्यात्, अतः ज्योतिषां स्तोमः कदाचित् स्यात्, अतः किमपि तथा नामकरणं जातं स्यात्। विशेषेण तु वैदिकं विधानम् अत्र द्रष्टव्यम्। अतः ज्योतिषः स्तोमः इति विग्रहे, ज्योतिषज्ञस् स्तोमसु इति अलौकिकविग्रहे च षष्ठी तत्पुरुषसमासः। तत्र ज्योतिस् स्तोम इत्यवस्थायां ज्योतिरायुषस्तोमः इत्यनेन सूत्रेण तत्र स्तोम इति शब्दस्य सकारस्य स्थाने मूर्धन्यत्वं ज्योतिस् ष्टोम, ज्योतिस् ष्टोम इत्यवस्थायां ष्टोम इत्यत्र यः तकारः वर्तते तस्य ष्टुनाष्टुः इत्यनेन तत्र टकारः, अतः ज्योतिस् ष्टोम इति लभ्यते। ज्योतिस् ष्टोम इत्यत्र ज्योतिस् इत्यस्य यः सकारः अस्ति तस्य ऋत्वं, तस्य विसर्गः, पुनः विसर्जनीयस्य सः इत्यनेन पुनः तस्य स्थाने सकारः, तस्य सकारस्य पुनः ष्टुत्वं ष्टुनाष्टुः इत्यनेन, अतः ज्योतिष् ष्टोम, ज्योतिष्टोम ष मूर्धन्ये षकारद्वयं मध्ये शोष्यते, ज्योतिष्टोमः इति रूपं सेत्स्यति। तत्र वाशरी इत्यनेन सूत्रेण विकल्पेन विसर्गपक्षे ज्योतिष्टोम इत्यपि रूपम् अस्माभिः उदाहर्तुं शक्यते। अग्रिमम् अत्र अग्रिमम् उदाहरणं भवति आयुष्टोमः इति। तर्हि तत्रापि विग्रहः कथम्? आयुषः स्तोमः, तत्र दीर्घायुनिमित्तीकृत्य कश्चन यागविशेषः यः क्रियते तस्य यागविशेषस्य नाम इदम् आयुष्टोमः। तत्रापि आयुसगसस्तोमसु इत्यवस्थायां षष्ठी इत्यनेन समासः, प्रातिपदिकसंज्ञा सुबुलुक् आयुस् स्तोम इत्यवस्थायां स्तोम इत्यस्य षत्वं ष्टुत्वम् आयुस् ष्टोम, पूर्ववत् आयुस् इत्यस्य तत्र ऋत्वं विसर्गत्वं विसर्जनीयस्य सः इत्यनेन सत्वं, पुनः तस्य सकारस्यापि ष्टुत्वम् आयुष् ष्टोम, आयुष्टोम सुसस्य ऋत्वविसर्गे सति आयुष्टोमः इति रूपं सिद्ध्यति। वाशरी इत्यनेन विकल्पेन तत्र नाम पक्षे विसर्गादेशे सति आयुष्टोम इत्यपि उदाहरणं भवति इत्यर्थः। अग्रे कथयति समासे किं नाम समासे, अत्रापि समासे अङ्गुले सङ्गः इत्यतः समासे इत्यनुवर्तते। अतः तत्र विग्रहवेलायां तु इदन्न सम्भवति। विग्रहे तु तत्र इदन्न सम्भवति नाम किन्न सम्भवति नाम षत्वन्न सम्भवति। विग्रहे तु ज्योतिषः स्तोमः इत्येव वक्तव्यम्, अथवा आयुषः स्तोमः इत्येव च वक्तव्यम् इति अस्ति कश्चन विशेषः एतत् सूत्रत्रये। इतोपि अस्माभिः मूर्धन्यादेशविधायकं सूत्रत्रयम् इतोपि पठितव्यं वर्तते। तद्वयम् अग्रिमपाठे पठिष्यामः। सद्यः अद्यतनपाठः अत्रैव उपसंह्रियते, मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च 18 पाठः एषः समासाश्रयविधिप्रकरणस्य समाप्तिं गतः। अग्रिमे पाठे 19 पाठे
पुनः वयं मिलामः। तावता नमः सर्वेभ्यः श्रोतृभ्यः।